पदार्थे वेदरागल्पे वैपस्वतंत्रे कलियुगे प्रणोपादे जम्बोद्धे बलदोषे बलतकण्ठे मेलाः दक्षिणदिग्भागे चाग्नेयपश्चात्कामिनो मध्यप्रदेशे यल्लम्बदेवालये समस्तदेवता ब्राह्मण हरिहरनन्दोऽस्मिन्वर्तमानवागचन्द्रमाणय श्रीप्रभातिषष्टिसंवत्सराणां मध्ये शोभकृतनाम संवत्सरे दक्षिणायने हेमन्तर्दो मार्गतिरमासे शुक्लमक्षं वासनावासरस्तु शुभनक्षत्रशुभयोगशुभकरण एवं गुणविशेषविशिष्टायां लक्ष्मीवासनयुक्तायाम् एवं गुणविशेषविशिष्टायां शुभदिनो अस्मिन् यजमानस्य गोत्रोद्भवस्य मुकुगोत्रोद्भवस्य वीरनारायणरेति नामधेश्या सरलम् नामन्याम्नीम् अस्याः पुत्रः गिरिधररेति नामधेश्य सह कुटुम्बानाम् अम्मा ఎవరి గోత్రాలు వాళ్ళ గోత్రాలు మనసులో చెప్పుకోండి